तर्हि गतदिवसे यत् पठितवन्तः ततः अग्रे चलिष्यामः। अद्य अस्ति सः अस्ति ते सन्ति। नाम एकवचने बहुवचने च कुत्र कथं प्रयोगः भवति इति वयं ज्ञास्यामः। तर्हि सः अस्ति ते सन्ति, सा अस्ति ताः सन्ति, तत् अस्ति तानि सन्ति, भवान् अस्ति भवन्तः सन्ति, भवती अस्ति अथवा भवती करोति, भवत्यः कुर्वन्ति। अत्र पश्यन्तु मध्ये मध्ये अस्मि इत्यस्यपि प्रयोगः अस्ति, अस्ति इत्यस्यपि प्रयोगः अस्ति। तर्हि सः अस्ति ते सन्ति, सः अस्ति सा अस्ति ताः सन्ति। सः अस्मि इति तु न भविष्यति, अहम् अस्मि, अहम् अस्मि वयं स्मः। अत्र तदर्थम् अहं चिन्तयामि मध्ये मध्ये अत्र कुत्र कथं परिवर्तनं करणीयम् इति स्वयमेव विचारः करणीयः अस्ति। तर्हि भवान् अत्र तृतीया पंक्ति चतुर्थ भागे अस्ति, चतुर्था तृतीय भागे। आम्, तदेव किञ्चित् अत्र मन्ये पीपीटी कारणात् स्यात् एवं, तदर्थमेव अत्र अस्ति। तर्हि तत्र भवन्तः एवं प्रयोगं कर्तुं शक्नुवन्ति। तद्ददाति तानि ददति, भवान् ददाति भवन्तः ददति, भवती करोति भवत्यः कुर्वन्ति, अहं करोमि वयं कुर्मः, अहं खादामि वयं खादामः। नाम सः सा तत् भवान् भवती अहम् इत्यादिकम् अनन्तरं बहुवचने ते ताः तानि भवन्तः भवत्यः वयम् एवं प्रयोगः अस्ति। यथात्र कथं सः अस्ति ते सन्ति, सा अस्ति ताः सन्ति, तत् अस्ति तानि सन्ति, भवान् ददाति भवन्तः ददति, भवती करोति भवत्यः कुर्वन्ति, अहं करोमि वयं कुर्मः, अहं ददामि वयं दद्मः, अहम् अस्मि वयं स्मः। एवं तत्र अग्रे पृष्ठे अस्ति एतस्य एवं गुणम् एवं वक्तव्यं स्वयमेव न। तर्हि एकम् एकं वाक्यं भवन्तः, एकं नाम सः सा तत् भवान् भवती अहम्, एकवचने बहुवचने च। शिक्षा नायक। भवती नृत्यति, भवत्यः नृत्यन्ति, सः करोति ते कुर्वन्ति। ग्रे। तापू चौधरी भवती वदिष्यति। सीता करोति, सीताः कुर्वन्ति। सीता करोति सीताः कुर्वन्ति। अस्तु, कादम्बिनी महोदय। आम् महोदय। सः पठति ते पठन्ति, सा नृत्यति ताः नृत्यन्ति, भवती गायति भवत्यः गायन्ति, भवान् पाठयति भवन्तः पाठयन्ति, अहं ददामि वयं दद्मः। सम्यक्। अग्रे अनामिके। अनामिके यहाँ कः अस्ति? आनंद कुमारी कैप्टन महोदय। आं महोदय। सा गायति ताः गायन्ति, अहं हसति वयं हसामः। अहं हसति, अहं हसामि अहं हसामि वयं हसामः, तत् चलति तानि चलन्ति, भवान् पृच्छति भवन्तः पृच्छन्ति, भवती पठति भवन्त्याः पठन्ति। भवत्यः
भवत्यः पठन्ति। अग्रे हर्षदा महोदय। आं महोदय। सः धावति, ते धावन्ति, सा पचति, ताः पचन्ति, तत् धाव तद् धावति, तानि धावन्ति, भवान् खादति, भवन्तः खादन्ति, भवती लिखति, भवत्यः लिखन्ति, अहं स्मरामि, वयं स्मरामः। सम्यक्। अग्रे चलामः। यथा तथा, जैसे तैसे। यथा शैत्यम् उत्तरभारते भवति तथा दक्षिणभारते न भवति। यथा दिल्लीनगरे प्रदूषणं भवति तथा अन्यत्र न भवति। यथा माता वदति तथा पुत्री करोति। यथा तेन्दुलकरः क्रीडति स्म तथा अहं न क्रीडामि। वा यथा पीटी उषा धावति स्म तथा राकेशः न धावति। यथा लता मंगेशकरः गायति तथा अन्ये न गायन्ति। यथा तथा। तत्र इतोपि यथा वाक्यानि अत्र दत्तानि सन्ति। यथा रजकः वस्त्रं क्षालयति तथा अहं न क्षालयामि। यथा पत्रकारः वार्तां लिखति तथा अहं न लिखामि। यथा अनुजः घटनां स्मरति तथा अग्रजः घटनां न स्मरति। यथा नर्तकी नृत्यति तथा अन्या कापि न नृत्यति। यथा नरेंद्र मोदी महोदयः भाषणं करोति तथा अन्यः न करोति। यथा सिंहः गर्जति तथा गजः न गर्जति। एवमेव यथा शशः चलति तथा कच्छपः न चलति। एवं प्रकारेण तत्र भवन्तः यथा तथा इत्यस्य उदाहरणानि वदन्तु, वाक्यं वदन्तु। महोदय, अहं चिन्तयामि एतत् सर्वं पाठनं जातमासीत् किं न? आम मुझे एक प्रश्न था कि शाकाहारी को क्या बोलेंगे, और नॉन वेजिटेरियन और वेजिटेरियन। शाकाहारी शाकाहारी एव। और नॉन वेजिटेरियन मांसाहारी। मांसाहारी बोलेंगे। आम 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 आम। धन्यवाद महोदय। तर्हि यथा तथा एकमेकम् उदाहरणं अन्ये एतत् पाठितवान् आसं न? गतकक्षायाम् आसीत् अथवा न आसीत्? महोदय अभवत् अभवत् एतत् न? सर्वम् एव अहमपि स्म इत्यस्यपि पाठनं जातमेव आसीत्। दिनचर्या अपि यतोहि अत्र किञ्चित् परिवर्तनम् अस्ति न, ततः तर्हि अन्ये सर्वमपि जातम् आसीत् न। सः इत्यस्यपि प्रयोगः अस्माभिः कृतः विना योगे, इतः एतद् न जातम् आसीत् न, केवलं त्वा प्रत्ययस्य प्रयोगः न। आम् महोदय। इदानीं त्वा प्रत्ययस्य प्रयोगविषये पश्यामः। त्वा प्रत्ययस्य प्रयोगः कुत्र भवति? एतस्य प्रयोगः तदा भवति यदा क्रियाद्वयं भवति। एकां क्रियां कृत्वा न, एका क्रिया भवति ततः परं द्वितीया क्रिया भवति। नाम तस्मिन्नेव अवसरे अन्या क्रिया अपरा क्रिया न भवति। एका क्रिया समाप्ता भवति ततः परं द्वितीया क्रिया भवति, तदा त्वा प्रत्ययस्य प्रयोगः भवति। भवतां प्रश्नः भविष्यति, क्रिया यदि समाप्ता न भवति तथापि यदि कार्यं भवति तदा किं भविष्यति? तदा तत्र भवति शत्रुप्रत्ययस्य प्रयोगः। किं कश्चित् किमपि वदति वा? तर्हि तत्र
अत्र एकम् इतोपि अस्ति, त्वाप्रत्ययस्य स्थाने लेप् प्रत्ययस्यपि आदेशः तत्र भवति, किन्तु तत्र किं भवति, यदा धातोः पूर्वम् उपसर्गाः भवन्ति तदा त्वप्रत्ययस्य स्थाने लेप् प्रत्ययः भवति। लेप् प्रत्ययस्य विधानं कथं भविष्यति तस्मिन् विषये वयम् अग्रे गमिष्यामः, तदा पठिष्यामः। इदानीं त्वप्रत्ययविषये चिन्तयामः। तर्हि त्वा करके, गच्छति गत्वा, जा करके अथवा जाकर, नमति नत्वा नमस्कार करके, पठति पठित्वा पढ़ करके, लिखति लिखित्वा, खादति खादित्वा, पश्यति यतोहि तत्र दृश्य धातुः अस्ति अतः दृष्ट्वा, नयति नीत्वा, पतति पतित्वा, क्रीडति क्रीडित्वा, करोति कृत्वा, भवति भूत्वा, पृच्छति पृष्ट्वा, स्मरति स्मृत्वा। अत्र वयं पश्यामः तदा अत्र किमस्ति, त्वप्रत्ययस्य प्रयोगं कृत्वा तत्र यथा णोति इति जातमस्ति शृणोति इति भविष्यति। शृणोति न अभवत्। तर्हि शृणोति श्रुत्वा, ददाति दत्त्वा, गृह्णाति गृहीत्वा, चलति चलित्वा, क्षालयति क्षालयित्वा, एवमेव अत्र त्वप्रत्ययस्य प्रयोगः भवति। अत्र भवन्तः द्रष्टुं शक्नुवन्ति, एकवारम् अहम् उच्चारयामि चेत् भवन्तः वदन्तु। त्यजति, इच्छति, रक्षति, तरति, तीर्त्वा, रोदिति, रोदित्वा न रुदित्वा, रुदित्वा इति। धरति, सूचयति, प्रेषयति, नयति, ताडयति, तर्जयति, दर्शयति, पाठयति, बोधयति, महोदय, पाठयति पठित्वा न भवति, पाठयति पठित्वा इति भवति यदा तत्र पठति। अत्र किमस्ति, णिच् प्रत्ययस्य प्रयोगः अस्ति। पाठयति, आम्, पढ़ाता है अतः पाठयित्वा। इदानीं पश्यामः, प्रयोगं पश्यामः। यथा हसामि इत्यस्य त्वप्रत्ययं किं भविष्यति, हसित्वा। यथा वाक्यमस्ति, सुनीलः सदैव हसति वदति। अत्र क्रियाद्वयमस्ति, सुनीलः हसति, अनन्तरं यदा हसनं तस्य समाप्तं भवति, अनन्तरं वदति। तदेव उक्तवान् खलु, एका क्रिया समाप्ता भवति, अनन्तरं द्वितीया क्रिया आगच्छति। समाप्ता न भविष्यति तदा तत्र शत्रुप्रत्ययस्य प्रयोगः भविष्यति, न तस्मिन्नेव काले यदि करोति कार्यम्। अतः अत्र किमस्ति, त्वालेपप्रत्ययोः मध्ये अत्र एका क्रिया समाप्ता भवति, ततः परम् अपरा क्रिया भवति। तर्हि सुनीलः सदैव हसति वदति इत्युक्ते पूर्वं सः हसितवान्, अनन्तरं वदनारम्भं करोति,
ततः सुनीलः सदैव हसित्वा वदति। तथैव अग्रे अस्ति छात्राः पठन्ति गच्छन्ति। तर्हि अत्र किमस्ति त्वाप्रत्ययमध्ये एकवचने भवतु अथवा बहुवचने द्विवचने बहुवचने वा समानमेव भवति। तर्हि छात्राः पठित्वा गच्छन्ति, लिखति लेखित्वा। अत्र इडागमः भवति तदा यथा वयं तत्र पठितवन्तः भविष्यत्काले लेखिष्यति इत्यादिकं तथैव अत्रापि भवति। तर्हि वन्दना लेखं लिखति गृहं गच्छति। वन्दना लेखं लेखित्वा गृहं गच्छति। लेखः लेखम्। अग्रे अस्ति करोति कृत्वा। महेशः भोजनं करोति नाटकं पश्यति। महेशः भोजनं कृत्वा नाटकं पश्यति। तथैव अत्र वाक्यानि दत्तानि सन्ति। एकः एकः कश्चित् वदेत्। कः वदिष्यति? शिक्षानायक। अहं स्नानं कृत्वा मन्दिरं गच्छामि। सम्यक्। अन्यः अत्र दत्तानि यानि वाक्यानि सन्ति तान्यपि भवन्तः वक्तुं शक्नुवन्ति। अत्र समस्या नास्ति। न भवतां यद् इच्छा तथानुगुणं भवन्तः कर्तुं शक्नुवन्ति। अग्रे कः वदिष्यति? संजना महोदया। बालकः गृहकार्यं कृत्वा भोजनं करोति। बालकः गृहकार्यं कृत्वा भोजनं करोति। सम्यक्। कादम्बिनी महोदया। आं महोदय। शिक्षकः पाठं पाठयित्वा गृहकार्यं ददाति। अत्र एकम् इतोपि अस्ति यत्र अहं दर्शितवान् आसं। लेखित्वा इत्यस्य न अत्र लिखित्वा अपि भवति। तदेव अहं चिन्तयान् आसम्। अत्र अधिकाधिकं तु लिखित्वा एव श्रुतवान् अस्मि न। तर्हि लेखित्वा अपि भवति किन्तु लिखित्वा अपि अत्र भवति। अन्यत्र तु प्रायः सर्वत्र एकारम् इडागमः एव भविष्यति। लेखिष्यति इत्यादिकं सर्वत्र केवलं तवतु प्रत्ययमध्ये तथैव भवति। यतोहि अनन्तरं वत् इति योजनीयं भवति। अन्यथा अनियर् मध्ये अपि लेखनीयः, तव्यत् मध्ये अपि लेखितव्यः न, ण्यत् मध्ये अपि लेख्यः इत्यादिकं लेखकः न अनेन भवति। सर्वत्र इडागमः अस्ति। अत्र द्वयमपि वाक्यं सम्भवति, लिखित्वा अपि लेखित्वा अपि। कादम्बिनी महोदया उक्तवती। आं महोदय। अस्तु। अनामिके। महेशः भोजनं कृत्वा नाटकं पश्यति। ओ, भोजनं कृत्वा पश्यति। अस्तु। राजेश्वरी महोदया। अहं गुरुं नमित्वा नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीं। ये लघुसिद्धान्तकौमुदीं पठितवन्तः आरम्भे एव अस्ति तस्य मङ्गलाचरणम्। पाठं गुरुवे नत्वा संस्कृतपाठम् आरम्भं करोमि। पुनः वदतु। गुरवे नत्वा। गुरवे कथं भविष्यति? गुरु महोदय। गुरुं नत्वा। अस्तु क्षम्यतां महोदय। गुरुं नत्वा संस्कृतपाठम् आरम्भं करोमि। संस्कृतपाठस्य आरम्भं करोति। विभज्य प्रयोगं वदति चेत्
आरभामि न, आम्। तस्य संस्कृतपाठस्य आरम्भं करोमि। अस्तु, अग्रे वदिष्यति अरुन्धती महोदय। मनोजः इति नाम्नः कश्चन अस्ति महोदयः? मनोज पाठक। आम् आम् महोदय। वाक्यं मनोजः सम्भाषणं पठति वदति। मनोजः भोजनं खादित्वा जलं पिबति। मोहनः भोजनं खादित्वा जलं पिबति। अस्तु, सम्यक्, बहु शोभनम्। अस्तु, अन्यः कः अवशिष्टः अत्र भवत्सु? अनुष्ठा वर्मा, अनन्तरम् आनन्दकुमारी कैप्टन महोदय। साम महोदय। मातः साम महोदय? धनं। साम महोदय नास्मि। साम नहीं बोले, आम बोले। मातः धनं दत्त्वा प्रसन्नः भवति। वा, अनावश्यकं भवती विसर्गं योजयति। दत्त्वा, दत्त्वा कुत्र कथं भविष्यति? मतलब वो धन दे रही ना, तो दत्त्वा प्रसन्न, ददाति प्रसन्नः भवति। इदानीं पुनः वाक्यं भवती वदतु। मातः, थोड़ा हम देर से समझते हैं। मातः धनं दत्त्वा प्रसन्नः भवति। माता धनं दत्त्वा न दत्त्वा, प्रसन्नः न प्रसन्ना, स्त्रीलिङ्गे अस्ति। माता धनं दत्त्वा प्रसन्ना भवति। शिक्षा नायक, एषा किम् उक्तवती? आं महोदय अथवा श्याम महोदय? अहं शृणोमि श्याम महोदय। श्याम नहीं बोले थे, आम बोले। भवत्यापि कर्णयोः दोषः अस्ति, सर्वदा एषा सम्यक् एव वदति। आं महोदय। आनन्दकुमारी कैप्टन महोदय वदिष्यति। आम् महोदय। पिता कार्यं कृत्वा विश्रामं करोति। कार्यं कृत्वा विश्रामं करोति। अत्र पदानि दत्तानि सन्ति, त्वा इत्यस्य प्रयोगं कृत्वा। अत्र यथा अत्र अस्ति PDF मध्ये असम्यक् अत्र आगतम् अस्ति। अत्र किमस्ति, दातुम् अत्र यथा आगतम् अस्ति न, नमति नत्वा। चलतु तु एवं न जाने अत्र किम् अस्ति, अत्र अशुद्धम् अशुद्धमपि दर्शयति। एतदपि कर्तयामि। अत्र भविष्यति भ्रमति भ्रमित्वा। यत्र सन्देहः तत्र भवन्तः प्रष्टुं शक्नुवन्ति। आवश्यकं नास्ति यत् PDF मध्ये अथवा यत्र अत्र लिखितं तत् रामबाण अस्ति। रामबाण किमपि नास्ति, दोषाः भवितुं शक्नुवन्ति अत्र। अतः भवन्तः स्वविवेकेन सुमत्या पठन्तु अत्र न। प्रायः अहं सम्यक् कृतवान् अस्मि, किन्तु एवमेव मध्ये मध्ये यदा कदा अत्र यथा पुनः अत्र दोषः अभवत्। शृणोति श्रुत्वा श्री इति अत्र लुप्तम्। अत्रापि अस्ति, न जाने फॉन्ट कारणात् अपि यदा कदा भवति, परिवर्तनं भवति तत्र। तर्हि मन्ये अत्र क्त्वा प्रत्ययस्य वाक्यप्रयोगं वयं दृष्टवन्तः। इदानीं संख्या कः पाठयितुं शक्नोति? शिक्षा नायक भवती पठतु। आं महोदय। एकं द्वे त्रीणि चत्वारि पञ्च
षट् सप्त अष्ट नव दश एकादश द्वादश त्रयोदश चतुर्दश पंचदश षोडश सप्तदश अष्टादश नवदश विंशतिः। अग्रे चलामि च। अग्रे अपि चलतु। एकविंशतिः द्वाविंशतिः त्रयोविंशतिः चतुर्विंशतिः पंचविंशतिः षड्विंशतिः सप्तविंशतिः अष्टाविंशतिः नवविंशतिः त्रिंशत् एकत्रिंशत् द्वात्रिंशत् त्रयस्त्रिंशत् चतुर्त्रिंशत् चतुर्मध्ये चतुस्त्रिंशत् पंचत्रिंशत् षट्त्रिंशत् सप्तत्रिंशत् अष्टत्रिंशत् नवत्रिंशत् अष्टात्रिंशत् नवत्रिंशत् चत्वारिंशत् एकचत्वारिंशत् द्वाचत्वारिंशत् तत्र द्वयमपि भवति किन्तु अधिकरूपेण प्रयोगः द्विचत्वारिंशत् त्रिश्चत्वारिंशत् चतुश्चत्वारिंशत् पंचचत्वारिंशत् षट्चत्वारिंशत् सप्तचत्वारिंशत् अष्टचत्वारिंशत् नवचत्वारिंशत् पञ्चाशत्। इदानीं 50 पर्यन्तम् एषा श्रावितवती न? तर्हि भवत्सु कः अन्यः आरम्भं करिष्यति? नाम 20 पर्यन्तं तु वयं पठितवन्तः एव, ततः अग्रे अपि संख्यायाः ज्ञानं स्यात्। तर्हि आनन्दकुमारी कैप्टन् महोदय, गणाध्यक्ष। आं महोदय। एकविंशतिः द्वाविंशतिः त्रयोविंशतिः चतुर्विंशतिः पञ्चविंशतिः षड्विंशतिः सप्तविंशतिः अष्टाविंशतिः नवविंशतिः एक निमेष 30। अग्रे यल्लिखितं तदेव पठिष्यन्ति चेत् कथं? भवती तु एवं वदति यथा अग्रे एकां कथां श्रावितवान् आसं न एकस्मिन् दिवसे, यथा 32 त्रयोत्रिंशत् चतुर्त्रिंशत् चतुः भवति अनन्तरं तस्य चतुस्त्रिंशत् पञ्चत्रिंशत् षड्त्रिंशत् सप्तत्रिंशत् अष्टात्रिंशत् नवत्रिंशत् चत्वारिंशत्। तत्र भवतां वारं वारं वदामि अहं, 40तः पूर्वं भवन्तः यथा अष्टादश अष्टाविंशतिः 38 अनन्तरं भवन्तः विकल्पेन ह्रस्वकारस्य अपि उच्चारणं कर्तुं शक्नुवन्ति, दीर्घाकारस्य अपि। नाम तत्र भवन्तः 48 अपि वक्तुं शक्नुवन्ति, 48 अपि वक्तुं शक्नुवन्ति, यथा तत्र भवताम् इच्छा। आं महोदय। किन्तु ततः पूर्वम् इच्छा न भविष्यति। अनामिका। एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एकादश द्वादश त्रयोदश चतुर्दश पंचदश चतुर्दश न दश चतुर्दश पंचदश षोडश सप्तदश अष्टादश नवदश विंशतिः एकविंशतिः द्वाविंशतिः त्रयोविंशतिः चतुर्विंशतिः पंचविंशतिः षड्विंशतिः सप्तविंशतिः अष्टाविंशतिः नवविंशतिः 30। अग्रे 31
द्वात्रिंशत् त्रयस्त्रिंशत् चतुस्त्रिंशत् पञ्चत्रिंशत् षट्त्रिंशत् सप्तत्रिंशत् अष्टात्रिंशत् ऊनचत्वारिंशत् चत्वारिंशत् एकचत्वारिंशत् द्विचत्वारिंशत् त्रिचत्वारिंशत् चतुश्चत्वारिंशत् पञ्चचत्वारिंशत् षट्चत्वारिंशत् सप्तचत्वारिंशत् अष्टचत्वारिंशत् ऊनपञ्चाशत् पञ्चाशत्। अस्तु पर्याप्तं बहुशोभनं उत्तमम्। ये उक्तवन्तः ते हस्तम् अधः कुर्वन्तु, तेन ज्ञानं भवेत् न, या कः उक्तवान् कः न उक्तवान्। राजेश्वरी महोदया। आं महोदय। 51 द्विपञ्चाशत् त्रिपञ्चाशत् चतुःपञ्चाशत् पञ्चपञ्चाशत् षट्पञ्चाशत् सप्तपञ्चाशत् अष्टपञ्चाशत् नवपञ्चाशत् षष्टिः एकषष्टिः द्विषष्टिः त्रिषष्टिः चतुष्षष्टिः पञ्चषष्टिः पंचषष्टिः पंचान पंच पंचषष्टिः षट्षष्टिः सप्तषष्टिः अष्टषष्टिः नवषष्टिः सप्ततिः एकसप्ततिः। पर्याप्तं शोभनम् उत्तमम्। अग्रे धापु चौधरी। महोदय उतत्ता भवती आरम्भं करोतु 21तः अग्रे। एकविंशति द्वाविंशति त्रयोविंशति चतुर्विंशति पञ्चविंशति षड्विंशति सप्तविंशति। विंशतिः इत्यस्य उच्चारणं सम्यक् स्यात्, विसर्गस्य अपि उच्चारणं सम्यक् स्यात्। भवत्याः ध्वनिः आगच्छति विंशति, न विंशति नास्ति, विंशतिः ह्रस्वैकारः अनन्तरं तस्मिन् विसर्गः। अष्टाविंशतिः नवविंशतिः त्रिंशत् एकत्रिंशत् द्वात्रिंशत् त्रयोत्रिंशत् त्रयस्त्रिंशत् चतुर्त्रिंशत् पञ्चत्रिंशत् षट्त्रिंशत् सप्तत्रिंशत् अष्टत्रिंशत् नवत्रिंशत् चत्वारिंशत् एकचत्वारिंशत् द्वाचत्वारिंशत् त्रिचत्वारिंशत् चतुश्चत्वारिंशत् चतुर्न भविष्यति, मूर्खे भविष्यति। चतुश्चत्वारिंशत् पञ्चचत्वारिंशत् षट्चत्वारिंशत् सप्तचत्वारिंशत् अष्टचत्वारिंशत् पञ्चाशत् अष्टचत्वारिंशत् अनन्तरं 50 नवपञ्चाशत् 48 के बाद सीधे 59। नवपञ्चाशत् 58 चलति स्म। नवचत्वारिंशत् पञ्चाशत्। इदानीं समीचीनं चलतु। अग्रे अन्यः कः पठितुम् इच्छति संख्यां? कश्चिदस्ति यः न पठितवान्? चलन्तु अग्रे चलामः। कश्चित् अपि न पठितुम् इच्छति चेत् समयविषये ज्ञानम् अस्माकं स्यात्। अत्र भवन्तः समयविषये पठितवन्तः सार्ध नाम साक्षात् भवति तर्हि 5 वादनं 2 वादनं 3 वादनं 4 वादनं 6 वादनम् इत्यादिकं यद्भवति। अनन्तरं सपाद एकं पादं सहितं पादेन सहितम् इति सपादं भवति। कुत्र सपाद 8 वादनं 10 मध्ये अस्ति चेत् सपाद 10 वादनं 12 मध्ये चेत् सपाद 12 वादनं। सार्ध अत्र साढ़े न हाफ क्वार्टर हाफ अथवा हाफ किं यत्किं भवति अर्धम् अस्ति 12तः 6 पर्यन्तम् अर्धं 6तः
द्वादशपर्यन्तम् अर्धं तु किन्तु आरम्भे एव अस्ति, तत्र किमपि संख्या नास्ति, कापि संख्या, अतः सार्ध इति उच्यते। तर्हि यथा अत्र दत्तमस्ति सार्धचतुर्वादनं, सार्ध अष्टवादनं, सार्धदशवादनं, सार्धद्वादशवादनम् इत्यादिकं भवति। यदा जागरन्ति सर्वे आगच्छन्ति। पादोन अष्टवादनम्, अग्रे अस्ति पादोन इत्युक्ते न्यूनम्, एकं पादं न्यूनं भवति यत्र पादोन, नाम 9 to 12 पर्यन्तं यः भवति, ऊन इत्यस्मिन् आरम्भः तस्य भविष्यति। महोदय द्वादशतः एतदपि जातम्। किमपि अत्र अग्रे भविष्यति, समयः जातः, किन्तु यदि भवन्तः तत्र अधिकं कर्तुम् इच्छन्ति, यतोहि अत्र संख्या तत्र पीपीटी मध्ये द्रष्टुं शक्नुमः, पीडीएफ मध्ये एवं भवति चेत् न ज्ञातुं शक्नुमः। तु वादनं तु जातमासीत्, सर्वेपि वक्तुं शक्नुवन्ति, सपादमध्ये अपि सार्धमध्ये अपि। समस्या कुत्र भवति, समयः तत्र दत्तः अस्ति, लिखितः अस्ति, यदि 5 इति लिखितमस्ति न, नाम 5 एका सूची अस्ति पञ्चमध्ये, अपरा सूची अस्ति एकमध्ये, नाम लघु आकारा या अस्ति सा पञ्चमध्ये भविष्यति, दीर्घाकारा या सूची सा एकमध्ये भविष्यति। तर्हि इत्युक्ते 5 निमेषाः अभवन्। 3 मध्ये भवति चेत् सपाद, 6 मध्ये भवति चेत् सार्ध, 9 मध्ये भवति चेत् पादोन। किन्तु ततः अग्रे क्या केवल 15, 30, 45 ही बचेंगे? यद्यपि तु भवन्ति। तदा तत्र यथा तत्र अत्र अधिकं योजयामः, कुत्र पर्यन्तं? 44 पर्यन्तं, 44 पर्यन्तं वयम् अधिकमिति योजयामः। न जाने कथम् अत्र आगतम् अस्ति, एकं गुर् ध्वनिं करोति। कुत्रापि अस्ति, चलतु। जीवाः सन्ति सर्वे यत्र कुत्रापि अटन्ति एव। न तर्हि ज्ञातवन्तः मम कथनस्य आशयः। यदि प्रथमा संख्या बृहदा सूची अस्ति एकमध्ये, तर्हि तत्र भविष्यति पञ्चाधिक पञ्चवादनं। 10 मध्ये अस्ति चेत् 10 पञ्चवादनं। 7 मध्ये अस्ति चेत् 35 पञ्चवादनम्। 8 मध्ये अस्ति चेत् 40 पञ्चवादनम्। एवं भवन्तः वक्तुं तत्र शक्नुवन्ति। तर्हि यथा यदि तत्र लिखितमस्ति 8-5, नाम तत्र अष्टवादनं भवति, तस्मिन् 5 निमेषाः अधिकाः, किं भविष्यति? 5+8 चतुर्मध्ये अस्ति संख्या, तदा 20+8 अधिक, तत्र संधिः भविष्यति 20 तर्हि तत्र एकं पदं लिखामः, तत्र समस्तपदं 20 अन्यथा तत्र भविष्यति 20 पञ्चवादनम्। अतः एकं पदमेव कुर्वन्तु, 20 पञ्चवादनं। 7 मध्ये अस्ति तदा 35 अनन्तरम् अधिक, तर्हि तकारस्य तत्र दकारः भविष्यति सन्धिः, तर्हि भविष्यति 35 अधिक न तु तधिक, 35 पञ्चवादनम्। मन्ये एतत्तु ज्ञातवन्तः। 44 पर्यन्तं नाम 44 पञ्चवादनं, 44 न 544 पर्यन्तम् अधिक इति योजयामः। 45 मध्ये तु पठितवन्तः एव न, 45 मध्ये यत् तत्र भवति किं? पादोन। ततः अग्रे नाम 9 तः 12 पर्यन्तं तत्र यदि सूची भवति तत्र ऊन इति योजयामः। यथा 11 मध्ये अस्ति सूची, 5 मध्ये इतः 6 तः पूर्वम् अस्ति सूची, लघ्वी सूची,
सूचिका बृहदा सूचिका अस्ति या अस्ति दर्शयति सा 11 मध्ये अस्ति। इत्युक्ते 6:00 5 पूर्वं तु तत्र भविष्यति किं 5:45 तत्र अधिकं यद् द्वितीयं भवति 5 मिनट बचे हैं 6 बजने में इति कथनस्य आशयः भविष्यति। अब 5:55 कहेंगे तो थोड़ा अच्छा नहीं लगता। तो 45 से लेकर के यहाँ 12 के बीच में यदि सुई रहती है बड़ी वाली तो वहां पर ऊन का प्रयोग करेंगे। ऊन इत्युक्ते न्यूनम 12तः अग्रे 44 पर्यन्तं 44 पर्यन्तं 44 तक वयं प्रयोगं कुर्मः अधिकं। 9तः 12 पर्यन्तम् एतन्मध्ये न्यूनं। तर्हि अत्र 11 मध्ये अस्ति सूची तदा 5:45 5 कम है, तब अब 5 कम है 5 बजने में नहीं 5:55 इति लिखितम् अस्ति चेत् 5:45 या अन्या संख्या अस्ति न 5 मिनट कम है 6 बजने में न। तथैव यदि अत्र दशोन अस्ति 10 मिनट कम है अथवा 9 मिनट 12 निमेषाः 14 निमेषाः 15 निमेषाः भवन्ति 15 मिनट कम है तदा तो पादोन भविष्यति। तो 14 मिनट कम से लेकर के 1 मिनट कम तक हम ऊन का प्रयोग करेंगे। ज्ञातवन्तः? महोदय। तर्हि एतस्य प्रयोगं भवन्तः रक्षन्ति। अत्र तु शान्तिमन्त्रः आगच्छति किन्तु तावत् भवन्तः किमपि श्रावयितुम् इच्छन्ति चेत् तावत् श्रावयन्तु। कस्यापि कापि जिज्ञासा अस्ति चेत् तदपि वदन्तु। महोदय 20 अधिक यदि वयं मध्ये गैफ् इति कृत्वा वदामः चेत् 20 न भवति। कुर्मः सन्धि कृत्वा किमर्थं न वदामः। भविष्यति? नाम सन्धियुक्तं पदं भवति चेत् समस्या न भवति। अन्यथा किं भवति सर्वेषां कृते तत्र सौविध्यं न भवति न समस्या भवितुं शक्नोति। तदर्थमेव सन्धिः आवश्यकं भवति। महोदय 2 बजे और 3 बजे को क्या कहेंगे? किम? 2 बजे हुए हैं और 3 बजे हुए हैं तो दोनों को क्या कहेंगे? 2 बजे को और 3 बजे को द्विवादनम के द्विवादनम त्रिवादनम त्रिवादनम। आम आम धन्यवाद महोदय। एकवादनम द्विवादनम त्रिवादनम चतुर्वादनम पंचवादनम आम आम षड्वादनम सप्तवादनम अष्टवादनम तत्र चलन्तु। तर्हि अग्रे चलामः। अग्रे आगच्छामः वयम्। अग्रे अस्ति पुल्लिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे च कथं तत्र प्रयोगः भवति इति वयं पश्यामः। प्रयोगः नाम तत्र वैविध्यं कथं भवति, कथं ज्ञातुं शक्नुमः, कः शब्दः कस्मिन् लिङ्गे अस्ति। तो सामान्यतः अत्र अकारान्त पुल्लिङ्गशब्दाः दत्ताः सन्ति यथा विद्यालयः, मयूरः, अश्वः, चिक्रोडः। इदानीम् आगन्तुम् इच्छति महोदय, चलतु। चिक्रोडः गायकः, युवकः, छात्रः इत्यादिकं। किन्तु तत्र इकारान्तमपि पदं यथा मुनिः, कविः, उकारान्तं पदं गुरुः, भानुः इत्यादिकं। स्वरिकारान्तपदं भ्राता, पिता, एते सर्वेपि शब्दाः पुल्लिङ्गे एव भवन्ति। तर्हि अकारान्तं त्यक्त्वा अपि अन्येपि शब्दाः पुल्लिङ्गे भवन्ति, किन्तु मुख्यरूपेण प्रायः अधिकाधिकतया अकारान्तस्य। अनन्तरम् अस्ति स्त्रीलिङ्गे आकारान्त स्त्रीलिङ्गम्, इकारान्त स्त्रीलिङ्गम्।
प्रायः आवश्यकम् अत्रापि नास्ति यत् आकारान्ते एव भवन्ति अथवा इकारान्ते एव, किन्तु मन्ये 90% अथवा 80% शब्दाः आकारान्ते इकारान्ते च भवन्ति। तर्हि यथा माला, बालिका, द्विचक्रिका, कुञ्चिका, शाटिका, इकारान्ते पश्यामश्चेत् देवी, युवती, द्रोणी, नर्तकी, वेल्लनी। अत्रैव पश्यामश्चेत् शिक्षा, हर्षदा, अनामिका, संजना, अनुष्ठा, रीता, विद्या, एते सर्वेपि शब्दाः स्त्रीलिङ्गशब्दाः। इकारान्ते स्त्रीलिङ्गे पश्यामश्चेत् अरुन्धती, इतोपि किमस्ति, कादम्बिनी, आनन्दकुमारी, राजेश्वरी, एते सर्वेपि शब्दाः ईकारान्त स्त्रीलिङ्गे सन्ति। देवी, युवती, घटी, द्रोणी इत्यादिकं। नपुंसकलिङ्गे अत्रापि भवति तत्र पुस्तकं, फलं, ज्ञानं, मानचित्रं, वातायनं, द्वारं, व्यजनं, फलकं, पुष्पं, शाकम् इत्यादिकं न। तत्र नाम फलानां नामानि, फलं भवति नपुंसकलिङ्गे, पुष्पं भवति, शाकं भवति इत्यादिकम्। एवमेव अस्माकं ज्ञानं भवति। अग्रे चलामः। यथा अत्र चित्रम् अस्ति न, तर्हि शाटिका कस्मिन् लिङ्गे? स्त्रीलिङ्गे। तर्हि इदानीं भवन्तः कश्चित् एतेषां नाम ये न जानन्ति तेषां कृते अस्ति अत्र चित्रसचित्रम्। तर्हि आरम्भं कः करिष्यति? राजेश्वरी महोदया पठतु, अन्ये पठन्तु। राजेश्वरी महोदया पाठयिष्यति। इदानीम् अस्माकं शिक्षिका अस्ति राजेश्वरी महोदया। शाटिका, चिक्रोडः, कुञ्चिका, युवकः, वेल्लनी, वातायनं। लिखितम् अस्ति यत्र गायकः, भवती वदति युवकः। कथं छात्राः पठिष्यन्ति? एवमेव पाठयिष्यति। क्षम्यतां। गायकः, वेल्लनी, वातायनं, ताडनी, द्वारं। कृपया क्षम्यतां महोदय। तर्हि कृपया क्षम्यतां। किमर्थम्? युवकः अहं वदामि अतः। चलतु, दोषाः भवन्ति, तमस्तु। वदिष्यामः तदैव तु दोषाः भविष्यन्ति, अनन्तरं सम्यक् भविष्यति। न वदिष्यामः चेत् न तु दोषाः भविष्यन्ति न तु सम्यक् भविष्यति। हर्षदा महोदया, भवती एव सर्वं पाठयिष्यति किम्? अग्रिमा शिक्षिका अस्ति हर्षदा महोदया। आं महोदय, प्रयासं करोमि महोदय। अत्र केवलं दृष्ट्वा वक्तव्यं, प्रयासः किमर्थं? देवः, बालकः, व्याघ्रः, वृक्षः, घटः। आधानिका, महिला, मयूरः, देवी, द्रोणी, भल्लुकः, वातायनं, द्वारम्। अत्र कुत्र कस्मिन् लिङ्गे अस्ति भवती जानाति? आं महोदय। न, आधानिका महिला, आधानिका महिला, द्रोणी स्त्रीलिङ्गे, मयूरः भल्लुकः पुल्लिङ्गे, वातायनं द्वारं नपुंसकलिङ्गे। चलतु। अनामिका अग्रे वदिष्यति कः पुल्लिङ्गे अस्ति, कः स्त्रीलिङ्गे, कः नपुंसकलिङ्गे। शुकः स्त्रीलिङ्गे। अच्छा। मार्गः नपुंसकलिङ्गे। वाह। व्याघ्रः पुल्लिङ्गे, गजः पुल्लिङ्गे,
स्यूतः नपुंसकलिङ्गे हरिणः पुल्लिङ्गे अस्तु। मोबाइल कस्मिन् लिङ्गे भवति? नपुंसकलिङ्गे पुंसकलिङ्गे। अत्र किमस्ति? अत्र उक्तवान् आसं न, अकारान्तं पदं प्रायः भवति विसर्गयुक्तं पुल्लिङ्गे एव। शुकः तोता अस्ति, नपुंसकलिङ्गे नास्ति। केवलं प्रायः अहं चिन्तयामि जनेषु मित्रमेव भवति, अन्यत् सर्वं पुल्लिङ्गे अथवा स्त्रीलिङ्गे। तर्हि अत्र शुकः, ते मित्रम् इत्युक्ते न जाने किमर्थं चिन्तितवन्तः यत् मित्रं पुरुषः अपि भवितुं शक्नोति, महिला अपि भवितुं शक्नोति न, अतः चिन्तितवन्तः नपुंसकलिङ्गे कुर्मः। उद्घाटयामि, 5 मिनट, 5 मिनट रुकिए, आ रहे हैं बोलने। तत्र चिन्तितवन्तः तदर्थं ते यत् पुरुषेषु अपि भविष्यति, तस्मिन् पुरुषाः अपि आगमिष्यन्ति, महिलाः अपि आगमिष्यन्ति, नाम पुल्लिङ्गे अपि स्त्रीलिङ्गे अपि। तदर्थं ते मित्रं नपुंसीकृतवन्तः। तत् मित्रं न, मित्रम् अस्ति। अन्ये सर्वेपि शब्दाः, शुकः तर्हि तोता अस्ति, नपुंसकलिङ्गे नास्ति, स्त्रीलिङ्गे किं भवति? किं शिक्षा नयति? एतस्याः स्त्रीलिङ्गे किं भविष्यति? एतस्य पदस्य हिन्द्यां वदतु, हिन्द्यां, संस्कृतेन। अन्यः यः कोऽपि जानाति वक्तुं शक्नोति। जैसे चूहा का चूहिया, हाथी का हथिनी, इसे तोता का किं भविष्यति? न जानन्ति वा भवन्तः? संस्कृते भवति न शुकी, जानाति। शुकी इति शुकी? भवति। शुकी इति भवति संस्कृते। तोती, तोता तोती न, तोती स्यात् मन्ये। चलतु, तर्हि अत्र भविष्यति शुकः पुल्लिङ्गे, मार्गः अपि पुल्लिङ्गे अस्ति न, यथा घटः पुल्लिङ्गे अस्ति, स्यूतः पुल्लिङ्गे अस्ति, नपुंसी न भवति न। वस्तूनि अपि आगच्छन्ति पुल्लिङ्गे, आवश्यकं नास्ति यत् न पुरुषाः एव भवन्ति। यथा दूरवाणी स्त्रीलिङ्गे भवति, घटी स्त्रीलिङ्गे भवति, व्याघ्रः, गजः, स्यूतः, हरिणः, ते सर्वेपि पदाः, सर्वेपि शब्दाः, सर्वाणि पदानि अत्र पुल्लिङ्गे एव सन्ति। महोदय, व्याघ्र का स्त्रीलिंग क्या होगा? व्याघ्रः इत्यस्य स्त्रीलिङ्गं मन्ये व्याघ्रा स्यात्, व्याघ्रा। व्याघ्र। और गज का स्त्रीलिंग? इदानीं संभावना एव अस्ति, एतत् दृष्ट्वा एव अहं वक्तुं शक्नोमि। यतोहि किमस्ति, यत्र कुत्रापि ताप् प्रत्ययस्यपि विधानं भवति, अथवा तत्र गीष् प्रत्ययस्यपि विधानं भवति। कुत्र किम् अस्ति, प्रायः गीप प्रत्ययस्यापि तस्मिन् किञ्चित् अधिकाधिकं न भवति, नारी, वैदी, ब्राह्मणी इत्यादिकम्। अनन्तरं सर्वत्रापि गीष् प्रत्ययस्य एव विधानं भवति न। अजा, एडका, मूषिका, बाला, वत्सा, गोडा, मन्दा, विलाता इत्यादि, गंगा, सर्वा, अत्र सर्वत्रापि टाप् प्रत्ययः अस्ति। चलन्तु, तर्हि एवमेव अत्र पदानि दत्तानि सन्ति, भवन्तः वयं श्वः द्रक्ष्यामः। ततः अग्रे अद्य सङ्गणके समस्या आगता आसीत्, पुनः अद्य अहं चिन्तयामि आदिनं मम कार्यं भविष्यति। यद् अहं निर्मितवान् आसं सर्वं, नाम यत् अधः पट्टिका गच्छति, यदा उपरि गच्छति, यदा गच्छति, तद् विवरणं भवति। पुनः अद्य न जाने कथं डिलीट् अभवत्, एव तु पुनः एतत् पुनः करणीयं भविष्यति मम कृते कार्यं। तर्हि शान्तिमन्त्रम् उक्त्वा वयं विरमामः। कक्षा याः रिकार्डिङ्ग् अस्ति शीघ्रमेव अपलोड् करिष्यामि। कस्यचित् प्रश्नः नास्ति?
नास्ति। नास्ति तर्हि शान्तिमन्त्रं करिष्यति अद्य धापु चौधरी। आं महोदय। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। नमो नमः। सम्यक्। निरामयः न निरामयाः। सर्वे नमो सन्तु नमः। निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। अस्तु तर्हि तावत् शुभं मङ्गलं। धन्यवादः सर्वेभ्योऽपि।